सुषदाभासेत मात्तायकं सेतु मामायकं सेतु निषसादुर्गुणामरुणः तस्यास्त्वा साम्राज्याय सुप्रभुः देवश्चत्वादवितुष्णोहस्ताभ्याम् अश्विनोर्भविषत्येन तेन स ब्रह्मवर्चसायाभिषिञ्जामि देवश्चत्वादवितुःप्रसवे अश्विनोर्बाहुभ्याम् पूष्णोहस्ताभ्याम् सरस्वत्यै भविषत्येन वीर्यायान्नात्यायाभिषिञ्जामि देवश्चत्वादवितुःप्रसवे अश्विनोर्बाहुभ्याम् पूष्णोहस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रीहृदयकुलायाभिषिञ्जामि अर्यमणम् बृहत्पतिमिन्द्रन्धानाय योदय वाजम् विष्ठवो धनस्पदेवो सवितारम् च वाजिनः सामहम् राजानम् रणमग्रमन्दारभामहे तालुक्याम् विष्णवो सूर्यम् ब्रह्माणम् च बृहत्पदयोः देवस्सत्ता शिवदुःप्रसवे अश्विनोर्बाहुभ्याम् पूष्णोहस्ताभ्याम् वृन्धामि पूष्णोहस्ताभ्याम् सरस्वत्यै विषत्यै देवाय कक्षाणापतये नमो नमो देवादिवस्कृतायोषधीनापतये नमो नमः उच्चैर्घोषाय क्रन्दयपतये नमो नमः कृत्स्ननेताय धावते सत्तरापतये नमः नमः सहमानाय दिव्याधिनः व्याधिनीनापतये नमो नमः ककुभाय नापतये नमो नमो निषङ्गिनैषधिपते तस्कराणापतये नमो नमो वञ्चते परिवञ्चते स्थायुपतये नमो नमो निचेरवे परिचरायारण्यानापतये नमो नमः श्रुताभिभ्यो जघापुंसभ्यमुष्णताम्पतये नमो नमो सिमभ्यो नक्तञ्जरभ्य प्रवृन्तानापतये नमो नमः क्षीणे गिरिचराय कुलञ्चानापतये नमो नमः इषुमध्यादण्डाभिभ्यश्च वो नमो नमः तन्मानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः शयानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रभ्यश्च वो नमो नमः कृष्णभ्यो दावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः